अथ श्री शुक्रस्तवराजिस्तोत्रम्। अस्य श्री शुक्रस्तोत्रस्य प्रजापतिर्षिः, अनुष्टुप्छन्दः, शुक्रो देवता, शुक्रप्रीत्यर्थं जपे विनियोगः। स्तोत्रम्। नमस्ते भार्गवश्रेष्ठ दैत्यदानवपूजित वृष्टिरोध प्रकर्त्रे च वृष्टिकर्ते नमो नमः। देवयानि पितस्तुभ्यं वेद वेदाङ्गपारग परेण तपसा शुद्धः शङ्करो लोकसुन्दरः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभासाभामिताम्बर। यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह। अस्तं याते ह्यरिष्टं स्वात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दित। जीवपुत्राय यो विद्यां प्रदा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारुण्यरूपाय नमस्ते कारणात्मने। स्तवराजमिमं पुण्यं भार्गवस्य महात्मन। यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलं। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो लभेद्राज्यं स्त्रीकामः स्त्रियमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं समाहिते। अन्यवारे तु होरायां पूजयेद्भृगुनन्दनं। रोगार्तो मुच्यते रोगां भ्यादार्तो मुच्यते भयात्। यद्यत् प्रार्थयते जन्तुस्तत् प्राप्नोति सर्वदा। प्रातःकाले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयाञ्छिवसन्निधम्। इति श्री ब्रह्मयामले शुक्रस्तोत्रं सम्पूर्णम्। अथ श्री शुक्रकवच। ॐ अस्य श्री शुक्रकवचस्तोत्रमन्त्रस्य भारद्वाज ऋषिः, अनुष्टुप्छन्दः, श्रीशुक्रो देवता, शुक्रप्रीत्यर्थे जपे विनियोगः। मृणालकुन्देन्दुपयोजसुप्रभं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः। नेत्रे दैत्यगुरुः पातु श्रोते मे चन्दनद्युतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। वचनं चोशनः पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधिः पातु कुच्छिं पातु मनोव्रजः। नाभिं भृगुत्सुतः पातु मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः। जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः। गुल्फो गुणनिधिः पातु पातु पादौ वराम्बरः। सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः। अथ श्री इन्द्रकृत श्रीमहालक्ष्म्यष्टकम्। श्रीगणेशाय नमः। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर्महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकस्तोत्रं यः पठे भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। नमस्ते भार्गवश्रेष्ठ दैत्यदानवपूजित वृष्टिरोध प्रकर्त्रे च वृष्टिकर्ते नमो नमः। देवयानि पितस्तुभ्यं वेद वेदाङ्गपारग परेण तपसा शुद्धः शङ्करो लोकसुन्दरः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभासाभामिताम्बर यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह अस्तं याते ह्यरिष्टं स्वात् तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दित जीवपुत्राय यो विद्यां प्रदा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारुण्यरूपाय नमस्ते कारणात्मने। स्तवराजमिमं पुण्यं भार्गवस्य महात्मन यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो लभेद्राज्यं स्त्रीकामः स्त्रियमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं समाहिते अन्यवारे तु होरायां पूजयेद्भृगुनन्दनं। रोगार्तो मुच्यते रोगां भ्यादार्तो मुच्यते भयात् यद्यत् प्रार्थयते जन्तुस्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयाञ्चैव सन्निधम्। इति श्री ब्रह्मयामले शुक्रस्तोत्रं सम्पूर्णम्। मृणालकुन्देन्दुपयोजसुप्रभं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः, नेत्रे दैत्यगुरुः पातु श्रोते मे चन्दनद्युतिः, पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः, वचनं चोशनः पातु कण्ठं श्रीकण्ठभक्तिमान्, भुजौ तेजोनिधिः पातु कुच्छिं पातु मनोव्रजः, नाभिं भृगुत्सुतः पातु मध्यं पातु महीप्रियः, कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः, जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः, गुल्फो गुणनिधिः पातु पातु पादौ वराम्बरः, सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर्महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकस्तोत्रं यः पठे भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः, त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। नमस्ते भार्गवश्रेष्ठ दैत्यदानवपूजित वृष्टिरोध प्रकर्त्रे च वृष्टिकर्ते नमो नमः। देवयानि पितस्तुभ्यं वेद वेदाङ्गपारग परेण तपसा शुद्धः शङ्करो लोकसुन्दरः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभासाभामिताम्बर। यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह अस्तं याते ह्यरिष्टं स्वात्। तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दित। जीवपुत्राय यो विद्यां प्रदा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारुण्यरूपाय नमस्ते कारणात्मने। स्तवराजमिमं पुण्यं भार्गवस्य महात्मन। यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलं। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो लभेद्राज्यं स्त्रीकामः स्त्रियमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं समाहिते। अन्यवारे तु होरायां पूजयेद्भृगुनन्दनं। रोगार्तो मुच्यते रोगां भयादार्तो मुच्यते भयात्। यद्यत् प्रार्थयते जन्तुस्तत् प्राप्नोति सर्वदा। प्रातःकाले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयाच्छिवसन्निधम्। इति श्री ब्रह्मयामले शुक्रस्तोत्रं सम्पूर्णम्। मृणालकुन्देन्दुपयोजसुप्रभं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः। नेत्रे दैत्यगुरुः पातु श्रोते मे चन्दनद्युतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। वचनं चोशनः पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधिः पातु कुच्छिं पातु मनोव्रजः। नाभिं भृगुत्सुतः पातु मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः। जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः। गुल्फो गुणनिधिः पातु पातु पादौ वराम्बरः। सर्वाण्यङ्गानि मे पातु स्वर्णमालापरिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते। शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी। सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी। सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी। मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी। योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे। महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी। परमेशी जगन्मातर्महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते। जगस्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकस्तोत्रं यः पठे भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः। त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। नमस्ते भार्गवश्रेष्ठ दैत्यदानवपूजित वृष्टिरोधप्रकर्त्रे च वृष्टिकर्ते नमो नमः। देवयानि पितस्तुभ्यं वेदवेदाङ्गपारग परेण तपसा शुद्धः शङ्करो लोकसुन्दरः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभासाभामिताम्बर। यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह अस्तं याते ह्यरिष्टं स्वात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दित जीवपुत्राय यो विद्यां प्रदा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारुण्यरूपाय नमस्ते कारणात्मने। स्तवराजमिमं पुण्यं भार्गवस्य महात्मन यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलं। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो लभेद्राज्यं स्त्रीकामः स्त्रियमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं समाहिते अन्यवारे तु होरायां पूजयेद्रिभुनन्दनं। रोगार्तो मुच्यते रोगां भ्यादार्तो मुच्यते भयात् यद्यत् प्रार्थयते जन्तुस्तत् प्राप्नोति सर्वदा। प्रातःकाले प्रकर्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयाञ्छिवसन्निधम्। इति श्री ब्रह्मयामले शुक्रस्तोत्रं सम्पूर्णम्। मृणालकुन्देन्दुपयोजसुप्रभं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः नेत्रे दैत्यगुरुः पातु श्रोते मे चन्दनद्युतिः पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः वचनं चोशनः पातु कण्ठं श्रीकण्ठभक्तिमान् भुजौ तेजोनिधिः पातु कुच्छिं पातु मनोव्रजः नाभिं भृगुत्सुतः पातु मध्यं पातु महीप्रियः कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः गुल्फो गुणनिधिः पातु पातु पादौ वराम्बरः सर्वाण्यङ्गानि मे पातु स्वर्णमालापरिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः। नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर्महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकस्तोत्रं यः पठे भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। नमस्ते भार्गवश्रेष्ठ दैत्यदानवपूजित वृष्टिरोध प्रकर्त्रे च वृष्टिकर्ते नमो नमः। देवयानि पितस्तुभ्यं वेद वेदाङ्गपारग परेण तपसा शुद्धः शङ्करो लोकसुन्दरः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभासाभामिताम्बर यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह अस्तं याते ह्यरिष्टं स्वात् तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्चुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दित जीवपुत्राय यो विद्यां प्रदा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारुण्यरूपाय नमस्ते कारणात्मने। स्तवराजमिमं पुण्यं भार्गवस्य महात्मन यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो लभेद्राज्यं स्त्रीकामः स्त्रियमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं समाहिते अन्यवारे तु होरायां पूजयेद्भृगुनन्दनं। रोगार्तो मुच्यते रोगां भ्यादार्तो मुच्यते भयात् यद्यत् प्रार्थयते जन्तुस्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयाञ्चैव सन्निधम्। इति श्री ब्रह्मयामले शुक्रस्तोत्रं सम्पूर्णम्। मृणालकुन्देन्दुपयोजसुप्रभं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु, भालं पातु ग्रहाधिपः, नेत्रे दैत्यगुरुः पातु, श्रोते मे चन्दनद्युतिः, पातु मे नासिकां काव्यो, वदनं दैत्यवन्दितः, वचनं चोशनः पातु, कण्ठं श्रीकण्ठभक्तिमान्, भुजो तेजोनिधिः पातु, कुच्छिं पातु मनोव्रजः, नाभिं भृगुत्सुतः पातु, मध्यं पातु महीप्रियः, कटिं मे पातु विश्वात्मा, उरु मे सुरपूजितः, जानुं जाड्यहरः पातु, जङ्घे ज्ञानवताम्बरः, गुल्फो गुणनिधिः पातु, पातु पादौ वराम्बरः, सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः, न तस्य जायते पीडा भार्गवस्य प्रसादतः। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते, शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी, सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी, सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी, मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी, योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे, महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी, परमेशी जगन्मातर्महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते, जगस्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकस्तोत्रं यः पठे भक्तिमान् नरः, सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं, द्विकालं यः पठे नित्यं धनधान्यसमन्वितः, त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं, महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। नमस्ते भार्गवश्रेष्ठ दैत्यदानवपूजित, वृष्टिरोध प्रकर्त्रे च वृष्टिकर्ते नमो नमः। देवयानि पितस्तुभ्यं वेदवेदाङ्गपारग, परेण तपसा शुद्धः शङ्करो लोकसुन्दरः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे, तारामण्डलमध्यस्थ स्वभासाभामिताम्बर। यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह, अस्तं याते ह्यरिष्टं स्वात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान्, विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दित। जीवपुत्राय यो विद्यां प्रदा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारुण्यरूपाय नमस्ते कारणात्मने। स्तवराजमिमं पुण्यं भार्गवस्य महात्मन। यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो लभेद्राज्यं स्त्रीकामः स्त्रियमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं समाहिते। अन्यवारे तु होरायां पूजयेद्भृगुनन्दनं। रोगार्तो मुच्यते रोगां भ्यादार्तो मुच्यते भयात्। यद्यत् प्रार्थयते जन्तुस्तत् प्राप्नोति सर्वदा। प्रातःकाले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयाञ्छिवसन्निधम्। इति श्री ब्रह्मयामले शुक्रस्तोत्रं सम्पूर्णम्। मृणालकुन्देन्दुपयोजसुप्रभं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः। नेत्रे दैत्यगुरुः पातु श्रोते मे चन्दनद्युतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। वचनं चोशनः पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधिः पातु कुच्छिं पातु मनोव्रजः। नाभिं भृगुत्सुतः पातु मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः। जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः। गुल्फो गुणनिधिः पातु पातु पादौ वराम्बरः। सर्वाण्यङ्गानि मे पातु स्वर्णमालापरिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते। शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी। सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी। सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी। मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी। योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे। महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी। परमेशी जगन्मातर्महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते। जगस्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकस्तोत्रं यः पठे भक्तिमान् नरः। सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं। द्विकालं यः पठे नित्यं धनधान्यसमन्वितः। त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं। महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। नमस्ते भार्गवश्रेष्ठ दैत्यदानवपूजित। वृष्टिरोध प्रकर्त्रे च वृष्टिकर्ते नमो नमः। देवयानि पितस्तुभ्यं वेद वेदाङ्गपारग। परेण तपसा शुद्धः शङ्करो लोकसुन्दरः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे। तारामण्डलमध्यस्थ स्वभासाभामिताम्बर। यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह। अस्तं याते ह्यरिष्टं स्वात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान्। विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दित। जीवपुत्राय यो विद्यां प्रदा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारुण्यरूपाय नमस्ते कारणात्मने। स्तवराजमिमं पुण्यं भार्गवस्य महात्मन। यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलं। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो लभेद्राज्यं स्त्रीकामः स्त्रियमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं समाहिते। अन्यवारे तु होरायां पूजयेद्भृगुनन्दनं। रोगार्तो मुच्यते रोगां भ्यादार्तो मुच्यते भयात्। यद्यत् प्रार्थयते जन्तुस्तत् प्राप्नोति सर्वदा। प्रातःकाले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयाञ्छिवसन्निधम्। इति श्री ब्रह्मयामले शुक्रस्तोत्रं सम्पूर्णम्। मृणालकुन्देन्दुपयोजसुप्रभं पीताम्बरं प्रसृतमक्षमालिनं। समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः। नेत्रे दैत्यगुरुः पातु श्रोते मे चन्दनद्युतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। वचनं चोशनः पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधिः पातु कुच्छिं पातु मनोव्रजः। नाभिं भृगुत्सुतः पातु मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः। जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः। गुल्फो गुणनिधिः पातु पातु पादौ वराम्बरः। सर्वाण्यङ्गानि मे पातु स्वर्णमालापरिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते। शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी। सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर्महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकस्तोत्रं यः पठे भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः। त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। नमस्ते भार्गवश्रेष्ठ दैत्यदानवपूजित वृष्टिरोध प्रकर्त्रे च वृष्टिकर्ते नमो नमः। देवयानि पितस्तुभ्यं वेद वेदाङ्गपारग परेण तपसा शुद्धः शङ्करो लोकसुन्दरः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभासाभामिताम्बर। यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह अस्तं याते ह्यरिष्टं स्वात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दित जीवपुत्राय यो विद्यां प्रदा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारुण्यरूपाय नमस्ते कारणात्मने। स्तवराजमिमं पुण्यं भार्गवस्य महात्मन यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो लभेद्राज्यं स्त्रीकामः स्त्रियमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं समाहिते अन्यवारे तु होरायां पूजयेद्भृगुनन्दनं। रोगार्तो मुच्यते रोगां भ्यादार्तो मुच्यते भयात्। यद्यत् प्रार्थयते जन्तुस्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयाञ्छिवसन्निधम्। इति श्री ब्रह्मयामले शुक्रस्तोत्रं सम्पूर्णम्। मृणालकुन्देन्दुपयोजसुप्रभं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः नेत्रे दैत्यगुरुः पातु श्रोते मे चन्दनद्युतिः पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः वचनं चोशनः पातु कण्ठं श्रीकण्ठभक्तिमान् भुजौ तेजोनिधिः पातु कुच्छिं पातु मनोव्रजः नाभिं भृगुत्सुतः पातु मध्यं पातु महीप्रियः कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः गुल्फो गुणनिधिः पातु पातु पादौ वराम्बरः सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर्महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकस्तोत्रं यः पठे भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। नमस्ते भार्गवश्रेष्ठ दैत्यदानवपूजित वृष्टिरोध प्रकर्त्रे च वृष्टिकर्ते नमो नमः। देवयानि पितस्तुभ्यं वेद वेदाङ्गपारग परेण तपसा शुद्धः शङ्करो लोकसुन्दरः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभासाभामिताम्बर यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह अस्तं याते ह्यरिष्टं स्वात् तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दित। जीवपुत्राय यो विद्यां प्रदा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारुण्यरूपाय नमस्ते कारणात्मने। स्तवराजमिमं पुण्यं भार्गवस्य महात्मन। यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो लभेद्राज्यं स्त्रीकामः स्त्रियमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं समाहिते। अन्यवारे तु होरायां पूजयेद्रिभुनन्दनं। रोगार्तो मुच्यते रोगां भ्यादार्तो मुच्यते भयात्। यद्यत् प्रार्थयते जन्तुस्तत् प्राप्नोति सर्वदा। प्रातःकाले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयाञ्छिवसन्निधम्। इति श्री ब्रह्मयामले शुक्रस्तोत्रं सम्पूर्णम्। मृणालकुन्देन्दुपयोजसुप्रभं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः। नेत्रे दैत्यगुरुः पातु श्रोते मे चन्दनद्युतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। वचनं चोशनः पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधिः पातु कुच्छिं पातु मनोव्रजः। नाभिं भृगुत्सुतः पातु मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः। जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः। गुल्फो गुणनिधिः पातु पातु पादौ वराम्बरः। सर्वाण्यङ्गानि मे पातु स्वर्णमालापरिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते। शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी। सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी। सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी। मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी। योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे। महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी। परमेशी जगन्मातर्महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते। जगस्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकस्तोत्रं यः पठे भक्तिमान् नरः। सर्वसिद्धिमवाप्नोति। राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं। द्विकालं यः पठे नित्यं धनधान्यसमन्वितः। त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं। महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। नमस्ते भार्गवश्रेष्ठ दैत्यदानवपूजित। वृष्टिरोध प्रकर्त्रे च वृष्टिकर्ते नमो नमः। देवयानि पितस्तुभ्यं वेद वेदाङ्गपारग। परेण तपसा शुद्धः शङ्करो लोकसुन्दरः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे। तारामण्डलमध्यस्थ स्वभासाभामिताम्बर। यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह। अस्तं याते ह्यरिष्टं स्वात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान्। विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दित। जीवपुत्राय यो विद्यां प्रदा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारुण्यरूपाय नमस्ते कारणात्मने। स्तवराजमिमं पुण्यं भार्गवस्य महात्मन। यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलं। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो लभेद्राज्यं स्त्रीकामः स्त्रियमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं समाहिते। अन्यवारे तु होरायां पूजयेद्भृगुनन्दनं। रोगार्तो मुच्यते रोगां भ्यादार्तो मुच्यते भयात्। यद्यत् प्रार्थयते जन्तुस्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयाञ्छिव सन्निधम्। इति श्री ब्रह्मयामले शुक्रस्तोत्रं सम्पूर्णम्। मृणालकुन्देन्दुपयोजसुप्रभं पीताम्बरं प्रसृतमक्षमालिनं। समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः। नेत्रे दैत्यगुरुः पातु श्रोते मे चन्दनद्युतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। वचनं चोशनः पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधिः पातु कुच्छिं पातु मनोव्रजः। नाभिं भृगुत्सुतः पातु मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः। जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः। गुल्फो गुणनिधिः पातु पातु पादौ वराम्बरः। सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते। शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी। सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर्महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकस्तोत्रं यः पठे भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः। त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। नमस्ते भार्गवश्रेष्ठ दैत्यदानवपूजित वृष्टिरोध प्रकर्त्रे च वृष्टिकर्ते नमो नमः। देवयानि पितस्तुभ्यं वेद वेदाङ्गपारग परेण तपसा शुद्धः शङ्करो लोकसुन्दरः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभासाभामिताम्बर। यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह अस्तं याते ह्यरिष्टं स्वात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दित जीवपुत्राय यो विद्यां प्रदा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारुण्यरूपाय नमस्ते कारणात्मने। स्तवराजमिमं पुण्यं भार्गवस्य महात्मन यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो लभेद्राज्यं स्त्रीकामः स्त्रियमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं समाहिते अन्यवारे तु होरायां पूजयेद्भृगुनन्दनं। रोगार्तो मुच्यते रोगां भ्यादार्तो मुच्यते भयात्। यद्यत् प्रार्थयते जन्तुस्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयाञ्छिवसन्निधम्। इति श्री ब्रह्मयामले शुक्रस्तोत्रं सम्पूर्णम्। मृणालकुन्देन्दुपयोजसुप्रभं पीताम्बरं प्रसृतमक्षमालिनं। समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः। नेत्रे दैत्यगुरुः पातु श्रोते मे चन्दनद्युतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। वचनं चोशनः पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधिः पातु कुच्छिं पातु मनोव्रजः। नाभिं भृगुत्सुतः पातु मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः। जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः। गुल्फो गुणनिधिः पातु पातु पादौ वराम्बरः। सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते। शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी। सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी। सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी। मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी। योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे। महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी। परमेशी जगन्मातर्महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते। जगस्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकस्तोत्रं यः पठे भक्तिमान् नरः। सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं। द्विकालं यः पठे नित्यं धनधान्यसमन्वितः। त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं। महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा।